आदिशङ्करास् अपरोक्ष अनुभूति गणपति ध्यानम् शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्रीमहागणाधिपतये नमः। गुरुध्यानम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। शिवादिगुरुभ्यो नमः। अथ आदिशङ्करास् अपरोक्ष अनुभूति श्लोका 1। श्रीहरिं परमानन्दम् उपदेष्टारम् ईश्वरम् व्यापकं सर्वलोकानां कारणं तं नमाम्यहम्। श्लोका 2। अपरोक्षानुभूतिर्वै प्रोच्यते मोक्षसिद्धये सद्भिरेषा प्रयत्नेन वीक्षणीया मुहुर्मुहुः। श्लोका 3। स्ववर्णाश्रमधर्मेण तपसा हरितोषणात् साधनं प्रभवेत् पुंसां वैराग्यादिचतुष्टयम्। श्लोका 4। ब्रह्मादिस्थावरान्तेषु वैराग्यं विषयेष्वनु यथैव काकविष्ठायां वैराग्यं तद्धि निर्मलम्। श्लोका 5। नित्यम् आत्मस्वरूपं हि दृश्यं तद् विपरीतगम् एवं यो निश्चयः सम्यग् विवेको वस्तुनः स वै। श्लोका 6। सदैव वासनात्यागः शमोऽयमिति शब्दितः निग्रहो बाह्यवृत्तीनां दम इत्यभिधीयते। श्लोका 7। विषयेभ्यः परावृत्तिः परमोपरतिर्हि सा सहनं सर्वदुःखानां तितिक्षा सा शुभा मता। श्लोका 8। निगमाचार्यवाक्येषु भक्तिः श्रद्धेति विश्रुता चित्तैकाग्र्यं तु सल्लक्ष्ये समाधानम् इति स्मृतम्। श्लोका 9। संसारबन्धनिर्मुक्तिः कथं स्यान्मे दयानिधे इति या सुदृढा बुद्धिः वक्तव्या सा मुमुक्षुता। श्लोका 10। उक्तसाधनयुक्तेन विचारः पुरुषेण हि कर्तव्यो ज्ञानसिद्ध्यर्थम् आत्मनः शुभमिच्छता। श्लोका 11। नोत्पद्यते विना ज्ञानं विचारेणान्यसाधनैः यथा पदार्थभानं हि प्रकाशेन विना क्वचित्। श्लोका 12। कोऽहं कथमिदं जातं को वै कर्तास्य विद्यते उपादानं किमस्तीह विचारः सोऽयमीदृशः। श्लोका 13। नाहं भूतगणो देहो नाहं चाक्षगणस्तथा एतद्विलक्षणः कश्चिद् विचारः सोऽयमीदृशः। श्लोका 14। अज्ञानप्रभवं सर्वं ज्ञानेन प्रविलीयते संकल्पो विविधः कर्ता विचारः सोऽयमीदृशः। श्लोका 15। एतयोर्यद् उपादानमेकं सूक्ष्मं सदव्ययम् यथैव मृद्घटादीनां विचारः सोऽयमीदृशः। श्लोका 16।
अहमेकोऽपि सूक्ष्मश्च ज्ञाता साक्षी सदव्ययः तदहं नात्र सन्देहो विचारः सोऽयमीदृशः। श्लोका 17 आत्मा विनिष्कलो ह्येको देहो बहुभिः आवृतः तयोरैक्यं प्रपश्यन्ति किमज्ञानमतः परम्। श्लोका 18 आत्मा नियामकश्चान्तः देहो बाह्यो नियम्यकः तयोरैक्यं प्रपश्यन्ति किमज्ञानमतः परम्। श्लोका 19 आत्मा ज्ञानमयः पुण्यो देहो मांसमयो शुचिः तयोरैक्यं प्रपश्यन्ति किमज्ञानमतः परम्। श्लोका 20 आत्मा प्रकाशकः स्वच्छो देहस्तामस उच्यते तयोरैक्यं प्रपश्यन्ति किमज्ञानमतः परम्। श्लोका 21 आत्मा नित्यो हि सद्रूपो देहो नित्यो ह्यसन्मयः तयोरैक्यं प्रपश्यन्ति किमज्ञानमतः परम्। श्लोका 22 आत्मनः तत्प्रकाशत्वं यत्पदार्थावभासनं नाज्ञादिदीप्तिवद्दीप्तिः भवत्यान्ध्यं यतो निशि। श्लोका 23 देहोऽहम् इत्ययं मूढो मत्वा तिष्ठन्त्यहो जनः ममायम् इत्यपि ज्ञात्वा घटद्रष्टेव सर्वदा। श्लोका 24 ब्रह्मैवाहं समः शान्तः सच्चिदानन्दलक्षणः नाहं देहो ह्यसद्रूपो ज्ञानम् इति उच्यते बुधैः। श्लोका 25 निर्विकारो निराकारो निरवध्योऽहमव्ययः नाहं देहो ह्यसद्रूपो ज्ञानम् इत्युच्यते बुधैः। श्लोका 26 निरामयो निराभासो निर्विकल्पोऽहमाततः नाहं देहो ह्यसद्रूपो ज्ञानम् इत्युच्यते बुधैः। श्लोका 27 निर्गुणो निष्क्रियो नित्यो नित्यम् इत्योऽहमच्युतः नाहं देहो ह्यसद्रूपो ज्ञानम् इत्युच्यते बुधैः। श्लोका 28 निर्मलो निश्चलोऽनन्तः शुद्धोऽहम् अजरोऽमरः नाहं देहो ह्यसद्रूपो ज्ञानमित्युच्यते बुधैः। श्लोका 29 स्वदेहं शोभनं त्यक्त्वा पुरुषाख्यं च सम्मतम् किं मूर्ख शून्यमात्मानं देहातीतं करोषि भोः। श्लोका 30 स्वात्मानं शृणु मूर्ख त्वं श्रुत्या युक्त्या च पूरुषम् देहातीतं सदाकारं सुदुर्दर्शं भवादृशाम्। श्लोका 31 अहं शब्देन विख्यात एक एव स्थितः परः स्थूलत्वनेकतां प्राप्तः कथं स्यात् देहकः पुमान्। श्लोका 32 अहं द्रष्टृतया सिद्धो देहो दृश्यतया स्थितः ममायमिति निर्देशात् कथं स्यात् देहकः पुमान्। श्लोका 33 अहं विकारहीनस्तु देहो नित्यं विकारवान् इति प्रतीयते साक्षात् कथं स्यात् देहकः पुमान्। श्लोका 34
यस्मात् परमिति श्रुत्वा तया पुरुषलक्षणम् विनिर्णीतं विशुद्धेन कथं स्याद् देहकः पुमान्। श्लोका 35 सर्वं पुरुष एवेति सूक्ते पुरुषसंज्ञके अप्युच्यते यतः श्रुत्या कथं स्याद् देहकः पुमान्। श्लोका 36 असङ्गः पुरुषः प्रोक्तो बृहदारण्यकेऽपि च अनन्तमलसंसृष्टः कथं स्याद् देहकः पुमान्। श्लोका 37 तत्रैव च समाख्यातः स्वयं ज्योतिर्हि पूरुषः जडः परप्रकाश्योऽयं कथं स्याद् देहकः पुमान्। श्लोका 38 प्रोक्तोऽपि कर्मकाण्डेन ह्यात्मा देहाद्विलक्षणः नित्यश्च तत्फलं भुङ्क्ते देहपातादनन्तरम्। श्लोका 39 लिङ्गं चानेकसंयुक्तं चलं दृश्यं विकारि च अव्यापकमसद्रूपं तत्कथं स्यात् पुमानयम्। श्लोका 40 एवं देहद्वयादन्य आत्मा पुरुष ईश्वरः सर्वात्मा सर्वरूपश्च सर्वातीतोऽहमव्ययः। श्लोका 41 इत्यात्मदेहभानेन प्रपञ्चस्यैव सत्यता यथोक्ता तर्कशास्त्रेण ततः किं पुरुषार्थता। श्लोका 42 इत्यात्मदेहभेदेन देहात्मत्वं निवारितम् इदानीं देहभेदस्य ह्यसत्वं स्फुटमुच्यते। श्लोका 43 चैतन्यस्यैकरूपत्वाद् भेदो युक्तो न कर्हिचित् जीवत्वं च मृषा ज्ञेयं रज्ज्वां सर्पग्रहो यथा। श्लोका 44 रज्ज्वज्ञानात् क्षणेनैव यद्वद्रज्जुर्हि सर्पिणी भाति तद्वच्चितिः साक्षाद् विश्वाकारेण केवला। श्लोका 45 उपादानं प्रपञ्चस्य ब्रह्मणोऽन्यन्न विद्यते तस्मात् सर्वप्रपञ्चोऽयं ब्रह्मैवास्ति न चेतरत्। श्लोका 46 व्याप्य व्यापकता मिथ्या सर्वम् आत्मेति शासनात् इति ज्ञाते परे तत्त्वे भेदस्यावसरः कुतः। श्लोका 47 श्रुत्या निवारितं नूनं नानात्वं स्वमुखेन हि कथं भासो भवेदन्यः स्थिते जाद्वयकारणे। श्लोका 48 दोषोऽपि विहितः श्रुत्या मृत्योर्मृत्युं स गच्छति इह पश्यति नानात्वं मायया वञ्चितो नरः। श्लोका 49 ब्रह्मणः सर्वभूतानि जायन्ते परमात्मनः तस्मादेतानि ब्रह्मैव भवन्तीत्यवधारयेत्। श्लोका 50 ब्रह्मैव सर्वनामानि रूपाणि विविधानि च कर्माण्यपि समग्राणि बिभर्तीति श्रुतिर्जगौ। श्लोका 51 सुवर्णाज्जायमानस्य
सुवर्णत्वं च शाश्वतम् ब्रह्मणो जायमानस्य ब्रह्मत्वं च तथा भवेत्। श्लोका 52 स्वल्पमप्यन्तरं कृत्वा जीवात्मा परमात्मनोः योऽवतिष्ठति मूढात्मा भयं तस्याभिभाषितम्। श्लोका 53 यत्राज्ञानाद् भवेद्वैतम् इतरस्तत्र पश्यति आत्मत्वेन यदा सर्वं नेतरस्तत्र चान्वपि। श्लोका 54 यस्मिन् सर्वाणि भूतानि ह्यात्मत्वेन विजानतः न वै तस्य भवेन्मोहो न च शोको द्वितीयतः। श्लोका 55 अयमात्मा हि ब्रह्मैव सर्वात्मकतया स्थितः इति निर्धारितं श्रुत्या बृहदारण्यसंस्थया। श्लोका 56 अनुभूतोऽप्ययं लोको व्यवहारक्षमोऽपि सन् असद्रूपो यथा स्वप्न उत्तरक्षणबाधतः। श्लोका 57 स्वप्नो जागरणे लीकः स्वप्नेऽपि जागरो न हि द्वयमेव लये नास्ति लयोऽपि ह्युभयोर्न च। श्लोका 58 त्रयमेवं भवेन्मिथ्या गुणत्रयविनिर्मितम् अस्य द्रष्टा गुणातीतो नित्यो ह्येकश्चिदात्मकः। श्लोका 59 यद्वन्मृदि घटभ्रान्तिं शुक्तौ वा रजतस्थितिं तद्वद् ब्रह्मणि जीवत्वं भ्रान्त्या पश्यति न स्वतः। श्लोका 60 यथा मृदि घटो नाम कनके कुण्डलाभिधा शुक्तौ हि रजतख्यातिः जीवशब्दस्तथा परे। श्लोका 61 यथैव व्योम्नि नीलत्वं यथा नीरं मरुस्थले पुरुषत्वं यथा स्थाणौ तद्वद्विश्वं चिदात्मनि। श्लोका 62 यथैव शून्ये वेतालो गन्धर्वाणां पुरं यथा यथाकाशे द्विचन्द्रत्वं तद्वत् सत्ये जगत् स्थितिः। श्लोका 63 यथा तरङ्गकल्लोलैः जलमेव स्फुरत्यलं पात्ररूपेण ताम्रं हि ब्रह्माण्डौघैः तथात्मता। श्लोका 64 घटनाम्ना यथा पृथ्वी पटनाम्ना हि तन्तवः जगन्नाम्ना चिदाभाति ज्ञेयं तत्तदभावतः। श्लोका 65 सर्वोऽपि व्यवहारस्तु ब्रह्मणा क्रियते जनैः अज्ञानान् न विजानान्ति मृदेव हि घटादिकम्। श्लोका 66 कार्यकारणता नित्यम् आस्ते घटमृदोर्यथा तथैव श्रुतियुक्तिभ्यां प्रपञ्चब्रह्मणोरिह। श्लोका 67 गृह्यमाणे घटे यद्वन् मृत्तिका अभाति वै बलात् वीक्ष्यमाणे प्रपञ्चेऽपि ब्रह्मैवाभाति भासुरम्। श्लोका 68 सदैवात्मा विशुद्धोऽपि यशुद्धो भाति वै सदा यथैव द्विविधा रज्जुः ज्ञानिनो अज्ञानिनो निशि। श्लोका 69 यथैव मृण्मयः कुम्भः तद्वद्देहोऽपि चिन्मयः
आत्मानात्मविभागोऽयं मुधैव क्रियते बुधैः। श्लोका 70। सर्पत्वेन यथा रज्जु रजतत्वेन शुक्तिका विनिर्णीता विमूढेन देहत्वेन तथात्मता। श्लोका 71। घटत्वेन यथा पृथ्वी पटत्वेनैव तन्तवः विनिर्णीता विमूढेन देहत्वेन तथात्मता। श्लोका 72। कनकं कुण्डलत्वेन तरङ्गत्वेन वै जलं विनिर्णीता विमूढेन देहत्वेन तथात्मता। श्लोका 73। पुरुषत्वेन वै स्थाणुः जलत्वेन मरीचिका विनिर्णीता विमूढेन देहत्वेन तथात्मता। श्लोका 74। गृहत्वेनैव काष्ठानि खड्गत्वेनैव लोहता विनिर्णीता विमूढेन देहत्वेन तथात्मता। श्लोका 75। यथा वृक्षविपर्यासो जलाद्भवति कस्यचित् तद्वद् आत्मनि देहत्वं पश्यत्यज्ञानयोगतः। श्लोका 76। ओतेन गच्छतः पुंसः सर्वं भातीव चञ्चलं तद्वदात्मनि देहत्वं पश्यत्यज्ञानयोगतः। श्लोका 77। पीतत्वं हि यथा शुभ्रे दोषाद् भवति कस्यचित् तद्वदात्मनि देहत्वं पश्यत्यज्ञानयोगतः। श्लोका 78। चक्षुर्भ्यां भ्रमशीलाभ्यां सर्वं भाति भ्रमात्मकं तद्वदात्मनि देहत्वं पश्यत्यज्ञानयोगतः। श्लोका 79। अलातं भ्रमणेनैव वर्तुलं भाति सूर्यवत् तद्वदात्मनि देहत्वं पश्यत्यज्ञानयोगतः। श्लोका 80। महत्त्वे सर्ववस्तूनाम् अणुत्वं ह्यतिदूरतः तद्वदात्मनि देहत्वं पश्यत्यज्ञानयोगतः। श्लोका 81। सूक्ष्मत्वे सर्ववस्तूनां स्थूलत्वं चोपनेत्रतः तद्वदात्मनि देहत्वं पश्यत्यज्ञानयोगतः। श्लोका 82। काचभूमौ जलत्वं वा जलभूमौ हि काचता तद्वदात्मनि देहत्वं पश्यत्यज्ञानयोगतः। श्लोका 83। यद्वदग्नौ मणित्वं हि मणौ वा वह्निता पुमान् तद्वदात्मनि देहत्वं पश्यत्यज्ञानयोगतः। श्लोका 84। अभ्रेषु सत्सु धावत्सु धावन्निव यथा शशी तद्वदात्मनि देहत्वं पश्यत्यज्ञानयोगतः। श्लोका 85। यथैव दिग्विपर्यासो मोहाद् भवति कस्यचित् तद्वदात्मनि देहत्वं पश्यत्यज्ञानयोगतः। श्लोका 86। यथा शशी जले भाति चञ्चलत्वेन कस्यचित् तद्वदात्मनि देहत्वं पश्यत्यज्ञानयोगतः। श्लोका 87। एवम् आत्मन्यविद्यातो देहाध्यासो हि जायते स एवात्मपरिज्ञानाल्लीयते च परात्मनि। श्लोका 88। सर्वमात्मतया ज्ञातं जगत्स्थावरजङ्गमम् अभावात् सर्वभावानां देहता चात्मनः कुतः।
श्लोक 89 आत्मानां सततं जानन् कालं नयमहामते प्रारब्धमखिलं भुञ्जन् नोद्वेगं कर्तुमर्हसि। श्लोक 90 उत्पन्ने अपि आत्मविज्ञाने प्रारब्धं नैव मुञ्चति इति यच्छ्रूयते शास्त्रे तन्निराक्रियतेऽधुना। श्लोक 91 तत्त्वज्ञानोदयात् ऊर्ध्वं प्रारब्धं नैव विद्यते देहादीनाम् असत्यत्वात् यथा स्वप्नः प्रबोधतः। श्लोक 92 कर्म जन्मान्तरीयं यत् प्रारब्धम् इति कीर्तितम् तत्तु जन्मान्तराभावात् पुंसो नैवास्ति कर्हिचित्। श्लोक 93 स्वप्नदेहो यथाध्यस्तत् तथैवायं हि देहकः अध्यस्तस्य कुतो जन्म जन्माभावे स्थितिः कुतः। श्लोक 94 उपादानं प्रपञ्चस्य मृद्भाण्डस्येव कथ्यते अज्ञानं चैव वेदान्तैः तस्मिन्नष्टे क्व विश्वता। श्लोक 95 यथा रज्जुं परित्यज्य सर्पं गृह्णाति वैभ्रमात् तद्वत्सत्यम् अविज्ञाय जगत् पश्यति मूढधीः। श्लोक 96 रज्जुरूपे परिज्ञाते सर्पभ्रान्तिर्न तिष्ठति अधिष्ठाने तथा ज्ञाते प्रपञ्चः शून्यतां व्रजेत्। श्लोक 97 देहस्यापि प्रपञ्चत्वात् प्रारब्धवस्थितिः कुतः अज्ञानि जनबोधार्थं प्रारब्धं वक्ति वै श्रुतिः। श्लोक 98 ईयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे बहुत्वं तन्निषेधार्थं श्रुत्या गीतं च यत्स्फुटम्। श्लोक 99 उच्यते अज्ञैर्बलाच्छै तत्तदानर्थद्वयागमः वेदान्तमतहानं च यतो ज्ञानमिति श्रुतिः। श्लोक 100 त्रिपञ्चाङ्गान्यतो वक्ष्ये पूर्वोक्तस्यैव सिद्धये तैश्च सर्वैः सदा कार्यं निदिध्यासनमेव तु। श्लोक 101 नित्याभ्यासादृते प्राप्तिः न भवेत् सच्चिदात्मनः तस्मात् ब्रह्मा निदिध्यासे जिज्ञासुः श्रेयसे चिरम्। श्लोक 102 यमो हि नियमस्त्यागो मौनं देशश्च कालतः आसनं मूलबन्धश्च देहसाम्यं च दृक्स्थितिः। श्लोक 103 प्राणसंयमनं चैव प्रत्याहारश्च धारणा आत्मध्यानं समाधिश्च प्रोक्तान्यङ्गानि वैक्रमात्। श्लोक 104 सर्वं ब्रह्मेति विज्ञानादि इन्द्रियग्रामसंयमः यमोऽयमिति सम्प्रोक्तो अभ्यसनीयो मुहुर्मुहुः। श्लोक 105 सजातीयप्रवाहश्च विजातीयतिरस्कृतिः नियमो हि परानन्दो नियमात् क्रियते बुधैः। श्लोक 106 त्यागः प्रपञ्चरूपस्य चिदात्मत्वावलोकनात् त्यागो हि महतां पूज्यः सद्यो मोक्षमयो यतः। श्लोक 107 यतो वाचो निवर्तन्ते
अप्राप्य मनसा सह यन्मौनं योगिभिः गम्यं तद्भजेत् सर्वदा बुधः। श्लोका 108 वाचो यस्मान्निवर्तन्ते तद्वक्तुं केन शक्यते प्रपञ्चो यदि वक्तव्यः सोऽपि शब्दविवर्जितः। श्लोका 109 इति वा तद्भवेन्मौनं सतां सहजसंज्ञितं गिरां मौनं तु बालानां प्रयुक्तं ब्रह्मवादिभिः। श्लोका 110 आदावन्ते च मध्ये च जनौ यस्मिन्न विद्यते येनेदं सततं व्याप्तं स देशो विजनः स्मृतः। श्लोका 111 कलनात् सर्वभूतानां ब्रह्मादीनां निमेषतः कालशब्देन निर्दिष्टो ह्यखण्डानन्दकोऽद्वयः। श्लोका 112 सुखेनैव भवेद्यस्मिन् निजस्रं ब्रह्मचिन्तनम् आसनं तद्विजानीयान् नेतरत् सुखनाशनम्। श्लोका 113 सिद्धं यत्सर्वभूतादि विश्वाधिष्ठानमव्ययम् यस्मिन् सिद्धाः समाविष्टाः तद्वै सिद्धासनं विदुः। श्लोका 114 यन्मूलं सर्वभूतानां यन्मूलं चित्तबन्धनं मूलबन्धः सदा सेव्यो योग्योऽसौ राजयोगिनाम्। श्लोका 115 अङ्गानां समतां विद्यात् समे ब्रह्मणि लीनताम् नो चेन्नैव समानत्व मृजुत्वं शुष्कवृक्षवत्। श्लोका 116 दृष्टिं ज्ञानमयीं कृत्वा पश्येत् ब्रह्ममयं जगत् सा दृष्टिः परमोदारा न नासाग्रावलोकिनी। श्लोका 117 द्रष्टदर्शनदृश्यानां विरामो यत्र वा भवेत् दृष्टिस्तत्रैव कर्तव्या न नासाग्रावलोकिनी। श्लोका 118 चित्तादिसर्वभावेषु ब्रह्मत्वेनैव भावनात् निरोधः सर्ववृत्तीनां प्राणायामः स उच्यते। श्लोका 119 निषेधनं प्रपञ्चस्य रेचकाख्यः समीरणः ब्रह्मैवास्मीति या वृत्तिः पूरको वायुरीरितः। श्लोका 120 ततस्तद्वृत्तिनैश्चल्यं कुम्भकः प्राणसंयमः अयं चापि प्रबुद्धानाम् अज्ञानां घ्राणपीडनम्। श्लोका 121 विषयेष्वात्मतां दृष्ट्वा मनसश्चितिमज्जनम् प्रत्याहारः स विज्ञेयो अभ्यसनीयो मुमुक्षुभिः। श्लोका 122 यत्र यत्र मनो याति ब्रह्मणस्तत्र दर्शनात् मनसो धारणं चैव धारणा सा परामता। श्लोका 123 ब्रह्मैवास्मीति सद्वृत्त्या निरालम्बतया स्थितिः ध्यानशब्देन विख्याता परमानन्ददायिनी। श्लोका 124 निर्विकारतया वृत्त्या ब्रह्माकारतया पुनः वृत्तिविस्मरणं सम्यक् समाधिर्ज्ञानसंज्ञकः। श्लोका 125 एवं चाकृत्य
कृत्रिमानन्दं तावत् साधु समभ्यसेत् वश्यो यावत् क्षणात् पुंसः प्रयुक्तः सद्भवेत् स्वयम्। श्लोका 126। ततः साधननिर्मुक्तः सिद्धो भवति योगिराट् तत्स्वरूपं न चैकस्य विषयो मनसो गिराम्। श्लोका 127। समाधौ क्रियमाणे तु विघ्ना न्यायान्ति वै बलात् अनुसन्धानराहित्याम् आलस्यं भोगलालसम्। श्लोका 128। लयस्तमश्च विक्षेपो रसास्वादश्च शून्यता एवं यद्विघ्नबाहुल्यं त्याज्यं ब्रह्मविदाशनैः। श्लोका 129। भाववृत्त्या हि भावत्वं शून्यवृत्त्या हि शून्यता ब्रह्मवृत्त्या हि पूर्णत्वं तथा पूर्णत्वम् अभ्यसेत्। श्लोका 130। ये हि वृत्तिं जहत्येनां ब्रह्माख्यां पावनीं परां वृथैव ते तु जीवन्ति पशुभिश्च समानराः। श्लोका 131। ये हि वृत्तिं विजानन्ति ज्ञात्वापि वर्धयन्ति ये ते वै सत्पुरुषा धन्या वन्ध्यास्ते भुवनत्रये। श्लोका 132। येषां वृत्तिः समावृद्धा परिपक्वा च सा पुनः ते वै सद्ब्रह्मतां प्राप्ता नेतरे शब्दवादिनः। श्लोका 133। कुशला ब्रह्मवार्तायां वृत्तिहीनाः सुरागिणः तेऽप्यज्ञानतया नूनं पुनरायान्ति यान्ति च। श्लोका 134। निमेषार्धं न तिष्ठन्ति वृत्तिं ब्रह्ममयीं विना यथा तिष्ठन्ति ब्रह्माद्याः सनकाद्याः शुकादयः। श्लोका 135। कार्ये कारणतायाता कारणे न हि कार्यता कारणत्वं स्वतो गच्छेत् कार्याभावे विचारतः। श्लोका 136। अथ शुद्धं भवेद्वस्तु यद्वै वाचामगोचरम् द्रष्टव्यं मृद्घटेनैव दृष्टान्तेन पुनः पुनः। श्लोका 137। अनेनैव प्रकारेण वृत्तिब्रह्मात्मिका भवेत् उदेति शुद्धचित्तानां वृत्तिज्ञानं ततः परम्। श्लोका 138। कारणं व्यतिरेकेण पुमानादौ विलोकयेत् अन्वयेन पुनस्तद्धि कार्ये नित्यं प्रपश्यति। श्लोका 139। कार्ये हि कारणं पश्येत् पश्चात् कार्यं विसर्जयेत् कारणत्वं स्वतो नश्येद् अवशिष्टं भवेन्मुनिः। श्लोका 140। भावितं तीव्रवेगेन यद्वस्तु निश्चयात्मना पुमांस्तद्भिः भवेच्छीघ्रं ज्ञेयं भ्रमरकीटवत्। श्लोका 141। अदृश्यं भावरूपञ्च सर्वमेतत् चिदात्मकं सावधानतया नित्यं स्वात्मानं भावयेद् बुधः। श्लोका 142। दृश्यं ह्यदृश्यतां नीत्वा ब्रह्माकारेण चिन्तयेत् विद्वान् नित्यसुखे तिष्ठेद् धिया छिद्रसपूर्णया। श्लोका 143।
येभिरङ्गैः समायुक्तो राजयोग उदाहृतः किञ्चित् पक्वकषायाणां हठयोगेन संयुतः। श्लोका 144। परिपक्वं मनो येषां केवलोऽयं च सिद्धिदः गुरुदैवतभक्तानां सर्वेषां सुलभो जवात् इति श्रीमद् शङ्कराचार्यविरचिता अपरोक्षा अनुभूतिः समाप्ता। क्षमा प्रार्थना। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव पुरुषोत्तम नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमा। ॐ